ऋणहर्ता गणेश स्तोत्र। ध्यान। ओम सिंदूरवर्ण द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणामि देवं। मूल पाठ। सृष्ट यादव ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वः शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वः कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थः पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ओम सिंदूरवर्ण द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणामि देवं। मूल पाठ। सृष्ट यादव ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वः शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वः कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थः पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ओम सिंदूरवर्ण द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणामि देवं। मूल पाठ। सृष्ट यादव ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे।
त्रिपुरस्य वधात् पूर्वः शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वः कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्धयर्थः पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ॐ सिन्दूरवर्णद्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणामि देवं। मूलपाठ। सृष्टयादौ ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वः शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वः कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्धयर्थः पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ॐ सिन्दूरवर्णद्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणामि देवं। मूलपाठ। सृष्टयादौ ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वः शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे।
तार्कस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्धयर्थ पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ॐ सिन्दूरवर्णद्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यैः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणमामि देवं। मूलपाठ। सृष्टयादौ ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्धयर्थ पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। ध्यान। ॐ सिन्दूरवर्णद्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यैः परिसेव्यमानं सिद्धैर्युक्तं तं प्रणमामि देवं। मूलपाठ। सृष्टयादौ ब्राह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना समयगर्जितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादिनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्धयर्थ पूजितो गणनायकः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठे नित्यं वर्षमेकं सामहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्।